नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषयोगविषयम् अधिकृत्य वयं चर्चां कुर्मः। अहं त्रिग्रहयोगचर्चामेव करोमि। अत्र त्रिग्रहयोगे प्रधान केन्द्रग्रहाः आदित्यः, गुरुः, शनिश्च भवति। तेषां योगः कीदृशः भवति, कीदृशं नरं स्वाधीनं करोति इत्येव अनेन श्लोकेन मया पठ्यते। भवन्तः आदौ श्लोकं शृण्वन्तु। असदृशकायः पूज्यः स्वजनद्वेष्यः सुदारसुतमित्रः नृपतिष्ठो विगतभयो जीवार्कजदिनकरे सहितैः। अत्र त्रिग्रहैः सहितैः। त्रिग्रहाः के भवन्ति? जीवः इत्यस्य गुरु इत्यर्थः। अर्कजः इत्यस्य अर्कपुत्रः सूर्यपुत्रः शनिः इत्यर्थः। दिनकरः इत्यस्य दिनं करोति इति दिनकरः आदित्यः। अतः जीव शनि आदित्यैः सहितैः। अत्र सहितः इत्यस्य सह योगे जातः सहितः। तेषां त्रयाणां योगे जातः सहितः। सहितैः एतैः त्रिग्रहयोगे जात सहितैः जातः पुमान् कः भवति? सः असदृशकायः भवति। तस्य कायस्य देहस्य सादृश्यं न अस्ति इत्यर्थः। साधारणतया नरस्य कायस्य सादृश्यमस्ति। अत्र असदृशकायः सः भवति। अतुल्यगात्रः सः भवति इत्यर्थः। असदृशं कायं यस्य सः असदृशकायः, अतुल्यकायः गात्रः इत्यर्थः। पुनः सः कीदृशः भवति? सः पूज्यः भवति। पूजयितुं योग्यः पूज्यः, सः पूजार्हः भवति इत्यर्थः। पुनः ईदृशः नरः स्वजनद्वेष्यः भवति। अत्र द्वेष्यः इत्यस्य द्वेष्टि इति द्वेष्यः इत्यर्थः। द्वेष्टि इति द्वेष्यः इति अस्य द्वेष्टः इति पदस्य विग्रहः। सः स्वजनैः द्वेष्टः भवति। सः स्वजनेन अथवा स्वजनैः विद्वेषपात्रयुक्तः नरः भवति इत्यर्थः। पुनः सः सुदारसुतमित्रः भवति। दाराजसुतश्च मित्रं च दारासुतमित्राणि। सुष्ठुदारासुतमित्राणि सुदारासुतमित्राणि। अस्य शोभना भार्या, शोभनः पुत्रः, शोभनं मित्रं च लभते। एतैः सुयोगैः वर्तमानः नरः भवति अस्मिन् त्रिग्रहयोगे इत्यर्थः। पुनः सः नृपतिष्ठः भवति। सः नृपतीनाम् इष्टः भवति। सः राजवल्लभः भवति। पुनः सः विगतभयः भवति। विगतं भयं यस्य सः विगतभयः, सः भयरहितः भवति, सः अभीतः भवति इत्यर्थः। अत्र येषां योगे जातनरः कीदृशः भवति? अस्य स्वभावविशेषः एव अत्र वयं चर्चां कुर्मः सन्ति। धन्यवादः।